अथ भावार्पितस्थलम् शिवे निश्चलभावेन शिवे निश्चलभावेन भावानां यत् भावानां भावार्पितमिदं प्रोक्तम् भावार्पितमिदं प्रोक्तम् शिवसद्भाववेदिभिः शिवसद्भाववेदिभिः चित्तस्थ सकलार्थानाम् चित्तस्थ सकलार्थानाम् मननं ननं यत्तु मानसे तदर्पणम् शिवे साक्षात् तदर्पणम् शिवे साक्षात् मानसो भाव उच्यते मानसो भाव उच्यते भाव एव हि जन्तुनाम् भाव जन्तुना कारणम् बन्धमोक्षयोः मोक्षयोः कारणम् बन्ध भावशुद्धौ भवेन् भावशुद्धौ भवेन्मुक्तिः विपरीते तु संस्मृतिः विपरीते तु संस्मृतिः भावस्य शुद्धिराख्याता भावस्य शुद्धिराख्याता शिवोऽहमिति योजना शिवोऽहमिति योजना विपरीतसमायोगे विपरीतसमायोगे कुतो दुःखनिवर्तनम् भूतो दुःखनिवर्तनम् भोक्ता भोग्यं भोजयिता भोक्ता भोग्यं भोजयिता सर्वमेतच्चराचरम् सर्वमेतच्चराचरम् सर्वमेत भावयन् शिवरूपेण शिवरूपेण शिवो भवति वस्तुतः शिवो भवति वस्तुतः मिथ्येति भावयन् विश्वम् मिथ्येति भावयन् विश्वम् विश्वातीतं शिवं स्मरन् विश्वातीतं शिवं स्मरन् सत्तानन्दचिदाकारम् सत्तानन्दचिदाकारम् कथं <t 45 stations> बद्धुमिहार्हति कथं बद्धुमिहार्हति <t 22> सर्वं कर्मार्चनं शम्भो सर्वं कर्मार्चनं शम्भो वचनं तस्य कीर्तनम् वचनं तस्य कीर्तनम् इति भावयतो नित्यम् इति भावयतो नित्यम् कथं स्यात् कर्म बन्धनम् कथं स्यात् कर्म बन्धनम् सर्वेन्द्रियगतम् सौख्यम् सर्वेन्द्रियगतं सौख्यम् दुःखम् वा कर्म सम्भवम् दुःखं वा कर्म सम्भवम् शिवार्थं भावयन् योगी शिवार्थं भावयन् योगी जीवन्मुक्तो भविष्यति जीवन्मुक्तो भविष्यति इति भावार्पितस्थलम्